विष्णवे तव विष्णवे विष्णवे तव विष्णवे श्रीवैष्णवाय नमः श्रुत्वा धर्मानशेषेण पावनाय च सर्वशः शान्तनवं पुनरेव अभ्यभाषत युधिष्ठिर उवाच किमेकं दैवतं लोके किं वापेयं परायणं सुगन्धगन्धमुच्यन्ता प्राप्नुर्मानवाशुभम् को धर्मः सर्वधर्माणां भवतः परमो वरः किं जपन्मुच्यते यद्यो जन्मसंसारबन्धना श्रीकृष्णोवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमं सुवर्णाम सहस्रेण पुरुषः सततो नरः तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययम् ध्यायन् सुवर्णमस्यं च यजमानस्तमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन् नित्यं सर्वदुःखादितो भवेत् ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महाद्भुतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिकतमो मदः यत्र पुण्डरीकाक्षं सवेर्जैर्नरः सदः परमं यो महत्ते